अभिवादये अहमस्मि नारायणदत्तमिश्रः अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे तावत् साम्प्रतं वार्ताः विस्तृतीकृताः। त्रयाणां देशानां यात्रायाः अन्तिमे चरणे प्रधानमन्त्री नरेन्द्रमोदी ह्यः ओमानदेशं सम्प्राप्तवान्। तत्र हि राजधान्यां मस्कत् नगरे तस्य भव्यम् अभिनन्दनम् अपि अभवत्। तावत् ओमानदेशस्य उपप्रधानमन्त्री शहाब बिन तारिक इत्यसौ प्रधानमन्त्रिणः नरेन्द्रमोदिनः विमानपत्तने स्वागतं विहितवान्। ध्यातव्यमस्ति यत् प्रधानमन्त्रिणः नरेन्द्रमोदिनः ओमानदेशं प्रति एषा द्वितीया यात्रा अस्ति। भारत ओमानदेशयोः मध्यगताः सम्बन्धाः अतिप्राचीनाः सुदृढाः च इति सुप्रसिद्धमेव। प्रधानमन्त्रिणः एषा यात्रा तस्मिन् समये भवति यदा उभौ देशौ स्वराजनयसम्बन्धानां 75तमीं वर्षसम्पूर्तिम् आचरन्तौ स्तः इति। तत्र हि ओमानदेशस्य उपप्रधानमन्त्रिणा शहाब बिन तारिक इत्येतेन साकं प्रधानमन्त्रिणः नरेन्द्रमोदिनः महत्त्वपूर्णोपवेशनं सञ्जातम्। उपवेशनावधौ उभौ नेतारौ विविधेषु प्रसङ्गेषु विचारविमर्शादिकं विहितवन्तौ। इतः पूर्वं प्रधानमन्त्री नरेन्द्रमोदी स्वीय यात्राक्रमे इथियोपिया देशस्य संसदं सम्बोधितवान्। इथियोपिया संसदि यदा प्रधानमन्त्रिणः नरेन्द्रमोदिनः भाषणं समाप्तम् अभवत् तदा तत्र उपस्थितैः सर्वैः उत्थाय प्रधानमन्त्रिणः ससम्मानम् अभिवादनं विहितम्। अत्र विशेषतः अवधेयास्पदमस्ति यत् इथियोपिया देशस्य संसदि सम्बोधनात् परं प्रधानमन्त्री मोदी साम्प्रतं यावत् जगतः 18 संख्याकानां देशानां संसत्सु स्वसम्बोधनं विहितवान् अस्ति। असौ वैश्विकसंस्थासु परिष्करणानुगुणम् अथ एतस्याः शताब्द्याः आकाङ्क्षानुगुणम् अपेक्षितं यदपि परिवर्तनमात्रं तस्य अथ ग्लोबल साउथ इत्येतस्य मञ्चस्य महत्त्वपूर्णस्तम्भत्वेन अस्ति। इथियोपिया देशस्य संसदि अपि तावत् प्रधानमन्त्रिणा मोदिना पुनरपि निरूपितं यत् ग्लोबल साउथ इत्याख्यमञ्चविशेषः सम्पूर्णसंसाराय अस्ति इति। As you roll out the Digital Ethiopia 2025 strategy, we are ready to share our expertise and our experience with Ethiopia. And we are honored that you have picked India as the trusted partner to develop the data center for your foreign ministry. प्रधानमन्त्री नरेन्द्र मोदी सहकृतः इथियोपिया देशस्य प्रधानमन्त्री अबी अहमद इत्यसौ तत्रत्यायाः संसदः सदनद्वयस्य अध्यक्षाभ्यां सह भारतस्य एकः वृक्षः मातुर्नाम्नि इत्येतस्य अभियानस्य अन्तर्गतं ह्यः पादपारोपणं विहितवान्। प्रधानमन्त्रिणः मोदिनः इथियोपिया देशस्य यात्रा माहात्म्यं निरूपयत् विदेशमन्त्रालयस्य वक्तव्यं ह्यः समायातम्। विदेशमन्त्रालये आर्थिकसम्बन्धानां सचिवः सुधाकर दलेला इत्यसौ उक्तवान् यत् इथियोपिया देशस्य प्रधानमन्त्री अबी अहमद अली इत्यसौ सर्वविधरूपम् आतङ्कवादं विनिन्दितवान् अथ आतङ्कवादं विरुध्य सञ्चाल्यमानेषु अभियानेषु भारताय पूर्णसमर्थनं प्रदातुं समर्थितं वचनमपि स्वकं प्रदत्तवान्। तावत् प्रधानमन्त्री मोदी एतद्वचनार्थं तस्मै धन्यवादवचनं ज्ञापितवान्। सचिवः अग्रे अवदत् यत् उभयोः देशयोः मध्ये अनेकसन्धिपत्रेषु अपि हस्ताक्षरणं जातम्। सुधाकर दलेला इत्यसौ इतोपि अवदत् यत् उभौ नेतारौ स्पष्टीकृतवन्तौ यत् भारत इथियोपिया इत्युभौ देशौ समावेशिनीं न्याययुताम् अथ नियमाधृतां वैश्विकव्यवस्थाम् अग्रे संवर्धयितुं प्रतिबद्धौ स्तः इति। गतदिने लोकसभायां मनरेगा इत्येतस्याः योजनायाः स्थाने प्रस्तूयमाने अशमः विकसित भारत जी इत्याख्ये विधेयके चर्चा जाता। तावत् एतस्मिन् उपवेशने ग्रामीणक्षेत्रेषु शतदिनानाम् अपेक्षया 25 दिनानां वृत्त्यवसरस्य प्रावधानं निहितमस्ति। लोकसभायां कांग्रेसदलीयेन सांसदेन जयप्रकाशेन एतस्मिन् विधेयके चर्चा समारब्धा। तावत् प्रत्युत्तरक्रमे केन्द्रीय कृषि ग्रामीण विकास मंत्री शिवराज सिंह चौहानः उक्तवान् यत् एतद्धि विधेयकं निर्धनजनेभ्यः अधिकं प्रभावी भवेत् इति।
एतेन सहैव एतद् विधेयकं मनरेगा इत्येतस्याः योजनायाः उन्नतरूपमस्ति इत्यपि तेन विशिष्य ख्यापितम्। ये बिल विकसित भारत के लिए विकसित गांव के निर्माण का बिल है, जिसमें 100 दिन जो रोजगार की गारंटी थी वो बढ़ा के 125 दिन कर दी गई है। हम रोजगार भी देंगे, लेकिन केवल रोजगार नहीं, जो महात्मा गांधी जी का सपना था स्वावलंबी गांव, वो स्वावलंबी, स्वयंपूर्ण, विकसित, गरीबी मुक्त और रोजगार युक्त गांव बनाने का ये बिल है। एकं राष्ट्रम् एकं निर्वाचनम् इत्याख्यं विशिष्टं विधेयकम् आलक्ष्य संघटितायाः संयुक्त संसदीय समित्याः उपवेशनं संसद्भवन परिसरे ह्यः सम्पन्नं जातम्। तावत् सञ्जातोपवेशने हार्वर्ड विश्वविद्यालयस्य प्राध्यापिका अथ IMF इत्येतस्य पूर्वोपप्रबन्धनिदेशिका प्रोफेसर गीता गोपीनाथ इत्यसौ अथ प्रधानमन्त्रिणः आर्थिकपरामर्शद परिषदः सदस्यः डॉ संजीव सान्यालः च समितेः समक्षं स्वीयान् विचारविशेषान् प्रस्तुतवन्तौ। अनतिचिरमेव कॉन्स्टिट्यूशन क्लब ऑफ इंडिया इत्यत्र आयोजिते ऐषमः श्रमाजीविका शिखरसम्मेलने देशस्य 16 केन्द्रीय श्रमिकसङ्घटनानि सम्मिल्य श्रमिकेषु नूतनश्रमसंहिता सम्बद्धानां भ्रमाणाम् अपाकरणाय अथ नूतनश्रमसंहितानां वास्तविकलाभानाम् एकैकं जनं यावत् तत्र प्रापणाय सत्सङ्कल्पम् अकुर्वन्। शिखरसम्मेलनस्य एतस्य उद्घाटनं केन्द्रीय श्रमाजीविका युवप्रकरण खेलमन्त्री डॉ मनसुख माण्डविया इत्यसौ विहितवान्। केन्द्रीय वाणिज्यिक समूह संघेन आयोजिते एतस्मिन् कार्यक्रमे देशस्य सर्वेभ्यः क्षेत्रेभ्यः आगताः प्रायः 200 संख्याकाः श्रमिकनेतारः, नियोक्तृसङ्घटनानां वरिष्ठप्रतिनिधयः अथ सामाजिकसुरक्षासंस्थाभिः सम्बद्धाः विशेषज्ञाः च उपस्थिताः आसन्। देश के 16 ट्रेड यूनियन एक मंच पर आके वर्कर्स के हित में, लेबर के हित में जो निर्णय हो रहा है, 4 लेबर कानून के रूप में हमारे लेबर के हितों को प्राथमिकता देते हुए उसको लागू करा गया है, उसके पर अवेयरनेस हो, उसके पर संवाद हो, इस हेतु से आप सब लोग एकत्रित हुए हैं। देश के प्रधानमंत्री हैं जो सफाई करने वाले श्रमिक के पैर धोते हैं और श्रमिक का सम्मान बढ़ाते हैं। दिल्ल्याः पर्यावरण वन वन्यजीव मंत्री मनजिंदर सिंह सिरसा इत्यसौ प्रदेशे प्रदूषणस्य नियन्त्रणार्थं प्रशासनेन विधीयमानानां प्रयासानां विषये आचिरादेव समग्र सूचनां प्रदत्तवान्। असौ भूतपूर्व प्रशासनम् आक्षेपन् उक्तवान् यत् प्रदूषणस्य रोगः एषः अस्मभ्यम् आम आदमी पार्टी इत्येतद्दलस्य प्रशासनेन प्रदत्तं। वयं च एतस्य उपचाराय सततं कार्यं कुर्मः इति। मनजिंदर सिंह सिरसा इत्यसौ ततः उक्तवान् यत् अनावृते स्थले अवकरादीनां दाहे अस्माभिः प्रतिबन्धः पूर्णतः विहितः। नियमोल्लङ्घने सति 5,000 राशेः अपि दण्डव्यवस्था कृता अस्ति। सहैव प्रदूषणनिवारणार्थं वैज्ञानिकानां समितिः अपि सङ्घटिता। एतदतिरिच्य अद्य प्रभृति PUC इत्यस्य अर्थात् अधिप्रदूषणनियन्त्रणस्य अनुपस्थित्यां जैवेन्धनतैलसंस्थात्रेभ्यः ज्वलनशीलेन्धनस्वरूपं तैलं न कश्चित् स्वीकर्तुं शक्नुयात्। अथ दिल्ल्याम् आगामिनम् आदेशं यावत् भवन विनिर्माणाय अपेक्षितवस्तूनाम् आनयनाय तत्पराणि वाहनानि निगडितानि स्युः। सहैव बाह्यानि B6 इत्येतत् मानकात् अल्पतराणां वाहनानां दिल्ल्यां प्रवेशे सति अपि कठोरकार्यान्वयनं जायेत। श्रीलङ्कादेशे अचिरादेव जातेन भीषणचक्रवातेन दित्वाः इत्याख्येन जनजीवनं दुष्प्रभावितं जातमासीत्। तावत् भारतीयसैन्यबलेन तत्र सागरबन्धु इत्याख्यम् अभियानं समारब्धमासीत्, यत् च सम्प्रति अवसितम्। एतदेवालक्ष्य भारतीयसेनायाः अस्थायी चिकित्साकेन्द्रस्य ततः प्रस्थानवेलायां श्रीलङ्कादेशस्य स्वास्थ्यजनसञ्चारमन्त्री नालिन्दा जयतिस्सा इत्यसौ भारतीयसेनाम् अथ भारतप्रशासनं प्रति आभारभावं प्रकटितवान्। एतेन सहैव असौ चिकित्सकीयसमूहस्य समर्पणम् अपि प्रशस्तवान्। भाजपा इत्येतद्दलीयः सांसदः अनुराग सिंह ठाकुरः अनतिचिरम् अवदत् यत् मोदी प्रशासनं देशे क्रीडायाः क्रीडकानां च विकासार्थं सततं विशेषतः प्रयतमानमस्ति इति। तेन ततः संसूचितं यत् देशः प्रमुखक्रीडायोजनार्थं
पूर्णतः सज्जः अस्ति। तदनुसारेण भारतप्रशासनं 37-200तमवर्षस्य ओलिम्पिक् प्रतियोगिता समायोजनार्थं स्वपक्षतः समुद्घोषं विधातुम् अतीव गम्भीरमस्ति इति। क्रीडावार्तायामेव बैडमिण्टन् वर्ल्ड टूर फाइनल्स् इत्येतस्यां प्रतियोगितायां सात्विकचिराग युगलेन जयेन सह स्वीयाभियानस्य समारम्भः विहितः। वस्तुतः भारतीययुगलेन चीनदेशीयक्रीडकौ लियांग वांग इत्येतौ अत्र पराजितौ। क्रिकेट क्रीडायाः 20-20 प्रारूपसमन्वितायां पञ्चस्पर्धासंवलितायां शृङ्खलायां भारत-दक्षिणाफ्रिकादेशयोः मिथः ह्यः चतुर्थी स्पर्धा लखनऊनगरे विनिर्धारिता आसीत्, परं तत्रत्य क्रीडाङ्गणे प्रदूषणसहकृतात्यधिकघननिहारकारणात् स्पर्धा न क्रीडिता जाता। एवं क्रीडानिरसनकारणात् साम्प्रतम् एतस्यां पञ्चस्पर्धासमन्वितायां शृङ्खलायां भारतं यतः पूर्वतः एव स्पर्धाद्वयं विजित्य अग्रेसरत्वं भजमानमस्ति, अतः शृङ्खलायां भारताय पराजयस्य न कथमपि अवकाशः अस्ति। ध्यातव्यमस्ति यत् श्वः अहमदाबादनगरे द्वयोः दलयोः मध्ये पञ्चमी अन्तिमा च स्पर्धा भविता। साम्प्रतं प्रमुखाः वार्ताः। प्रधानमन्त्रिणः नरेन्द्रमोदिनः मस्कत् नगरे जातं भव्यं स्वागतम्। अद्य ओमानदेशस्य सुल्तान् हैथम बिन तारिक इत्येतं सम्मिल्य प्रधानमन्त्री कुर्यात् द्विपक्षस्तरीयं संवादं। देशद्वयमध्ये अद्य सम्भाव्यमानानि अनेकसहमतिज्ञापनपत्रेषु हस्ताक्षराणि। लोकसभायाम् अद्यापि प्रवर्तिता स्यात् विकसित भारत जी रामजी इत्याख्यं विधेयकमालक्ष्य विशिष्टा चर्चा। ह्यः निशीथकालं यावत् जातायां चर्चायां सर्वैः दलैः सम्बद्धाः सांसदाः प्रस्तुतवन्तः विधेयकाधृतान् विचारान्। राज्यसभायां परमाणुऊर्जायाः उपयोगसम्बद्धे विधेयके भवेत् अद्य चर्चा। लोकसभायां ह्यः पारितं गतम् एतद् विधेयकम्। अथ बैडमिण्टन् वर्ल्ड टूर फाइनल्स् इत्येतस्यां प्रतियोगितायां सात्विकचिराग युगलेन जयेन सह स्वीयाभियानस्य विहितः समारम्भः। भारतीययुगलेन चीनदेशीयक्रीडकौ लियांग वांग इत्येतौ पराजितौ। एतेन सह एव एतद् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।